लङ्कायां शाङ्करी देवी कामाक्षी काञ्चिकापुरे। प्रद्युम्ने शृङ्खला देवी चामुण्डी क्रौञ्चपट्टने। अलम्पुरे जोगुलाम्बा श्रीशैलभ्रमराम्बिका। कोल्हापुरे महालक्ष्मी मुहुर्ये एकवीरा। उज्जयिन्यां महाकाली पीठिकायां पुरुहूतिका। ओढ्यायां गिरिजादेवी माणिक्यदक्षवाटिके। हरिक्षेत्री कामरूपी प्रयागे माधवेश्वरी। ज्वालायां वैष्णवी देवी गया माङ्गल्यगौरिका। वारणास्यां विशालाक्षी काश्मीरेषु सरस्वती। अष्टादशसु पीठानि योगिनामपि दुर्लभम्। सन्ध्याकाले पठेन्नित्यं सर्वशत्रुविनाशनं। सर्वरोगहरं दिव्यं सर्वसम्पत्कारं शुभम्।